శ్రీవేదం వేదం వందే జగద్గురు పరిపూర్ణ పరబ్రహ్మస్వరూపులైనటువంటి దివ్య వేద భగవత్ స్వరూపులారా మనము అనేకమైనటువంటి సూక్తాలను అధ్యయనం చేసుకున్నాము చేస్తూ ఉన్నారు కూడా మరి ప్రతి ఇంట్లో ప్రతి వాళ్ళకి కావలసినటువంటిది శ్రీ సూక్తం అది లక్ష్మీ అమ్మవారి యొక్క స్వరూపం కనుక ప్రతి ఒక్కరూ చదవాలనుకుంటారు పారాయణ చేయాలనుకుంటారు దానికి మరి పుస్తకాలు చూసి చదువుతుంటారు కాబట్టి తప్పులు వస్తున్నటువంటి ఒక భయం కూడా ఉంటుంది కాబట్టి అటువంటి భయం పోవటానికి ఏ విధంగా ఉంటుందో వేదములో అదే విధంగా మనం నేర్చుకోవటానికి అనుదాత్త ఉదాత్త స్వరితములతో మనం అందిస్తున్నాం కాబట్టి మీరందరూ కూడా ఈ స్త్రీ సూక్తాన్ని సుస్వర సస్వరంగా భావభరితంగా భక్తితో దీన్ని మీరు ఒక వంద పర్యాయాలు విన్నట్లయితే కంఠస్థం అయిపోతుంది ఏ విధంగా మేము చెప్తూ ఉన్నామో విధంగా మీకు కంఠస్థం అవుతుంది కాబట్టి ఇదే సూక్తంతో మీరు ప్రతిరోజు కూడా ఇంట్లో పూజ చేసుకోవచ్చు హోమం చేసుకోవచ్చు ముఖ్యంగా ప్రతి స్త్రీకి భారతదేశంలో ఉండవలసినటువంటి సూక్తం ఇది ఎందుకంటే ప్రతి ఒక్కరూ కూడా మరి లక్ష్మీ కృపాకటాక్షాన్ని కోరుకుంటారు కాబట్టి ఆ లక్ష్మీదేవి అనుగ్రహం ఉంటేనే ఇల్లు బాగా నడుస్తుంది కాబట్టి ఈ సూక్తంతో మీరు రోజు మూడు పూట్లుగాన్ని పారాయం చేసుకుంటే ఒక్కసారి పారాయం చేయడానికి మీకు రెండు మూడు నిమిషాలే పడుతుంది ఆ విధంగా మూడు పర్యాయాలను పారాయం చేసినట్లయితే అమ్మవారి యొక్క అనుగ్రహం బాగుంటుంది ఇల్లు కూడా బాగుంటుంది కాబట్టి మీరు బాగుండాలని మీరందరూ కూడా ఈ సరస్ లక్ష్మీ అనుగ్రహానికి పాత్ర అవుతారని భావిస్తూ శ్రీ సూక్తాన్ని అందిస్తున్నాము జాగ్రత్తగా అధ్యయనం చేయండి చదువుకోండి తరించండి ఓ हिरण्यवर्णं हरिणी ओ हिरण्यवर्णा हरिणी ओ हिरण्यवर्णां हरिणी सुवर्णरजतस्रजा सुवर्णरजतस्रजा सुवर्ण चन्द्रां हिरण्मयीं लक्ष्मीं चन्द्रां हिरण्मयीं लक्ष्मीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो म लक्ष्मी मनपगामिनी लक्ष्मी मनपगामिनी लक्ष्मीमनपगामिनी यस्यां हिरण्यं विन्देयम् यस्यां हिरण्यं विन्देयम् यस्यां हिरण्यं विन्देयम् गामश्वं पुरुषानहम् अश्वपूर्वाँ रथमध्याम् अश्वपूर्वा रथमज्ज्ञा अश्वपूर्वा रथमज्जा हस्तिनाद प्रबोधिनी हस्तिनाद प्रबोधिनी हस्तिनाद प्रबोधिनी श्रियं देवेमुपह्वये श्रियं देवि श्रियं देवी श्रीर्मा देवी जुषताम् श्रीर्मा देवी जुषदा श्रीर्मा देवी जुषदा हिरण्यप्राकाराम् आर्द्राञ्ज्वलन्ती तृप्तान् तर्पयन्ति आर्द्राञ्ज्वलन्ती तृप्तान् तर्पयन्ति आर्द्राञ्जलन्ती तृप्तान् तर्पयन्ति पद्मे स्थिता पद्मवर्णा पद्मे <cooking बद्में> स्थिता पद्मवर्णा पद्मे मिहोपह्वये तामि श्रियम् तामिहो पह्वये श्रियम् तामिहो बह्वये श्रियं, तामि श्रियं।, तामि श्रियं। चन्द्रां प्रभासा यश सा ज्वलन्ती चन्द्राम् प्रभासा श्रियल्लोके देवजुष्टामुदारियल्लोके देवजुष्टामुदारा श्रियल्लोके देवजुष्टामुदार त्वम् पद्मिनीमीं शरण प्रपद्ये लक्ष्मीर्मे नश्यतान्त्वाे अलक्ष्मीर्म्यतान्त्वा अलक्ष्मीर्णेनश्यतान्त्वा औदित्यवर्णे आदित्यवर्णे जातः वनस्पतिस्तव वृक्षोऽथ बिल्वः वनस्पतिस्तव वृक्षोऽथ बिल्वाः वनस्पतिस्तव वृक्षोथ बिल्वाः तस्य फलानि तपसानुदन्तु तस्य फलानि तपसानुदन्तु तस्य फलानि तपसा मायान्तरायाश्च बाह्या अलक्ष्मीः मायान्तरायाश्च बाह्या अलक्ष्मीः मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां मान्देव सखः उपै तु मान्देव सखः उपैतुमान् कीर्ति मणिना सह कीर्ति मणिना सह कीर्ति मणिना सह प्रादुर्भूतोस्मे राष्ट्रेस्मिन् प्रादुर्भूतोस्मे राष्ट्रेस्मिन् प्रादुर्भूतोस्मे ददातु मे श्रुतिपासमलां ज्येष्ठाम् श्रुतिपासमला ज्येष्ठा श्रुतिपाशामलाञ ज्येष्ठा अलक्ष्मीन्नाशयाम्यहम् अलक्ष्मीन् नाशयाम्यहम् अलक्ष्मीन् नाशयाम्यहम् अभूतिम समृद्धिञ्च सर्वा निर्णुतमे गृहात् सर्वा निर्णतमे गृहात् सर्वा निर्नतमे गृहात् गन्धद्वारान्तुराधर्षाम् गन्धद्वारा तुराधर्षाम् गन्धद्वारा नित्यपुष्टाङ्करिषिणी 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 ईश्वरेगुं सर्वभूतानाम् ईश्वरेगुं सर्वभूतानाम् ईश्वरेगुं सर्वभूतानाम् ो श्रीयम् पक्वे श्रिय दवाहो श्रीयम् श्रिय भजतु भजत श्री भजत श्री भजत अलक्मीर्मे नश्यतो अलक्में अलक्ष्मी पश्यतु मनसक्का ममाूतिम् मनसक्का ममाभूतिम् मनसा का ममाभूतिम् वाचस् सत्यमशीमही वाचस्सत्यही वाचस्सत्यमशीमही पशुनागु रूपमन्नस्य पशुनागु रूपमन्नस्य पशुनागु महि श्रीश्रियतायशः महि श्रीश्रयतायशः महि श्रीश्रियतायशः कर्दमेन प्रजाभूता कर्दमेन प्रजाभूता कर्दमेन प्रजाभूता मयि सम्भव कर्दमा मयि सम्भव गर्दमा मयि सम्भव कर्दमा श्रियं वासय मे कुले श्रियं वासय मे कुले श्रियं वासय मे कुले मातरं पद्ममालिनीं मातरं पद्ममालिनीं मातरम् पद्ममालिनी आपसृजन्तु स्निग्धानी आप सृजन्तुस्निग्धानी ृजन्त स्निग्धानि गृहे चिक्ली समे गृहे चिक्ली समे गृहे निच देवीं मातरम् निच देवीं मातरम् निच देवीं मातरम् श्रियं वासय मे कुले पुष्करिणीं पुष्टिम् आर्द्रा पुष्करिणीं पुष्टिम् आर्द्रां पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनीं पृङ्गला पद्ममालिनीं पृङ्गला पद्ममालिनी चन्द्रां हिरण्मये लक्ष्मीं चन्द्रा हिरण्मयी लक्ष्मी मावः जत वेदो महावः वेदो महावेदो महाव और्द्रं सुवर्णां हेममालिनीं सुवर्णां हेममालिनीं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं सूर्यां हिरण्मयीं लक्ष्मीं सूर्यां मिरण्मयीं लक्ष्मीं गतवे दोम आवह लक्ष्मीमनपगामिनी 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 यस्यां हिरण्यं प्रभूतं गावः यस्यां हिरण्यं प्रभूतं गावः यस्यां हिरण्यं प्रभूतं गावः दास्य पुरुषानहम् विद्महे विष्णुपत्न्यै च धीमहि महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि महादेव्यै च विद्महे विष्णुपत्यन्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् तन्न ओ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजा ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजाम् ॐ हिरण्यवर्णां हरिणीं चन्द्रा िरण्मयी लक्ष्मीं जातवेदो महाभह चन्द्रा हिरण्मयी जातवेदो महाभः चन्द्रां हिरण्मयी जातवेदो महाभः तां जातवेदो जातवे लक्ष्मी मनपगामिनी महावह जात वेदो लक्ष्मी मनपगामिनी यस्यां हिरण्यं विन्दे यङ्गामश्वम् पुरुषानहम् यस्यां हिरण्यं विन्दे यङ्गामश्वं पुरुषानहम् यस्यां निरण्यम् विन्देयङ्गामश्वम् पुरुषानम् अश्वपूर्वाम् रथमध्याम् हस्तिनाद प्रबोधिनी अश्वपूर्वा रथमध्याम् हस्तिनाद प्रबोधिनी अश्वपूर्वा रथमध्याम् श्रियन् देवीमुपक्वये श्रीर्मा देवी जुषता श्रियन् देवीमुपक्वये श्रीर्मा देवी जुषताम् श्रियन् देवीमुपक्वये श्रीर्मा देवी जुषता सां सोऽस्मितं हिरण्यप्राकारमाद्रा ज्वल्लंतिम् तृत्तां तर्प्पयंतिम् काम्चो स्मितां निरन्यत्रागार्ण पद्मे स्थिताम् पद्मवर्णान्तामिहोपक्वये श्रियम् पद्मे स्थिताम् पद्मवर्णान्तामिहोपक्वये श्रियम् पद्मे स्थिताम् पद्मवर्णान्तामिहोपक्वये श्रियम् चन्द्राम् प्रभासा यशसा ज्वलन्तीं श्रिय लोके देवजुष्टामुदारा चन्द्राम् प्रभासाय यशसा लोके श्रियल्लोके देवजुष्टामुदारा चन्द्राम् प्रभासाय यशसा ज्वलन्ति श्रियल् लोके देव जुष्टामुदारा ॐ पद्मिनी मीं शरणमहम् प्रपद्य लक्ष्मी

वृक्षोऽथ बिल्वः आदित्यवर्णे जातो वनस्पतिस्तव वृक्षोऽथ बिल्वः आदित्यवर्णे पसोधि वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसानु रायाश्च मायान्त बाह्या अलक्ष्मीः तस्य फलानि तदानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः तस्य फलानि तदानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मीः उपैतु मां देव सखः कीर्तिश्च मणिना सह उभैतु मान् देव सखः कीर्तिश्च मणिना माम् देव सख कीर्तिश्च मलिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्ति वृद्धिन् ददातु मे प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्ति ददातु मे प्रादुर्भोत् पासामलां ज्येष्ठाम लक्ष्मीर्नाशयाम्यहम् श्रुतिपासामलाञ ज्येष्ठाम लक्ष्मिर्नाशयाम्यहम् श्रुतिपासामलाञ ज्येष्ठाम लक्ष्मिर्नाशयाम्यहम् अभूतिम समृद्धिं च सर्वान् निर्णुद मे गृहात् अभूतिम समृद्धिञ्च सर्वान्

ईश्वरे गुं सर्वभूतानान्तामि होपक्वये श्रियम् ईश्वरे गुम् सर्वभूतानान् तामि होपक्वये श्रियम् ईश्वरे गुं सर्वभूतानान् तामि होपक्वये श्रियं श्रीर्मे भजतु श्रीर्मे भजतु अलक्ष्मीर्मे नश्यतु अलक्ष्मीर्मे नश्यतु अलक्ष्मीर्मे नश्यतु मनसा मम कृतिं वाच सत्यमशीमही मनसाका मम कृतिं वाच सत्यमशीमही मनसा मम पशूनागुं रूपमन्नस्य महिश्री श्रयताय यशः पशूनागुं रूपमनस्य महिश्री श्रयताय यशः पशूनागु रूपमन् ी श्री श्रयता यशः कर्दमेन प्रजाभूता मयि सम्भव कर्दमा कर्दमेन प्रजाभूता मयि सम्भव कर्दमा कर्दमेन प्रजाभूता मयि सम्भव कर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनी श्रियं वासय मे कुले मातरं पद्ममा वासय मे कुले मातरं पद्ममालिनी आपसृजन्तस्निग्धानि चिक्ली तव स गृहे आपसृजन्तस्निग्धानि चिक्ली तव स गृहे आपसृजन्त स्निग्धानि चिक्ली तव गृहे नीच देवीं मातरं श्रियं वासय मे कुले निच देवीं मातरं श्रियं वासये च देवी मातरं श्रियं वासयुले आर्द्रा पद्ममालिनी आर्द्रा पुष्करिणीं पुष्टिं पिङ्गलां पद्ममालिनी आर्द्रा पुष्करिणीं पुष्टिम् पिङ्गला पद्ममाल चन्द्रां हिरण्मयीं लक्ष्मीं जतवेदो मावह। चन्द्रामयी लक्ष्मी जो महाभारं लक्ष्मीं यः करिणी यष्टिं सुवर्णां हेममालिनी आर्द्रा यष्टिं सुवर्णामेव मारि सूर्यां हरण्मजीं लक्ष्मीं जातवेदो मावह हजात वेदो लक्ष्मीमनपगामिनी वेदो लक्ष्मी मनपगामिनी महाबजात वेदो लक्ष्मी मनपगामिनी यस्यां हिरण्यं प्रभूतं गाव दास्यो विन्देयं पुरुषानहम् यस्यां भूतङ्गावस्य श्वानुविन्द यं पुरुषानहम् यस्यां हि गण्यं प्रभूतङ्गाव दास्य श्वानुविन्द यं पुरुषानहम् महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि देव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् तन्नो लक्ष्मीः प्रचोदयात् तन्नो लक्ष्मीः प्रचोदयात् ॐ शान्तिः शान्तिः शान्तिः